शिवमानसस्तोत्रम् रत्नैकल्पितमासनं हिमजलैः स्नानं स दिव्यावरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनम् जीचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तदां दीपं देवदयानिधिपशुपते दे। हृत्कल्पितं गृह्यतां सौवर्णे मणिकण्डरत्नरचिते पात्रे घृतं पायसम् भक्ष्यं पञ्चविधं पयोदधयुतं द्रम्भापलं स्वादुदम् शाकानामयुतं जलं रुचिकरं कर्पूरकण्डोज्वलं ताम्बूलं मनसा मया विरचितं भक्त्वा प्रभो स्वीकरो छत्रं सामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहुलकलागीतं च रुच्यं तदा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा एतत् समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजं गृहाण प्रभो आत्मत्वं गिरिजामतिः सहचराः प्राणः शरीरं गृहम् पूजा ते विषयोपभोगरचनानिद्रासमाधिस्थितिः संसार पदयो प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदकिलं सम्बोधत सम्बोतवाराधनं करचरणकृतं वा कर्म वा कयजं वा श्रवणनयन जम्बा मानसं वा परादं विहितमवितं वा सर्वमेतक्षमस्व शिवशिवकरुणाद्दिश्रीमहादेभो शिवशिवकरुणादि श्रीमहादेभो